शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्। शान्ताकारं भुजगशयनं सकलमङ्गलकारणं तुभ्यं नमामि नमामि श्रीपति त्रिजगपति नारायणम्।